अवापरणे कर्मे लिखति मनुवर। मनुवर्णे फलमिदम् एकस्यापि वर्णस्य यदि कर्णे प्रवेशः स्यात् चेत् तस्य ईदृशं फलं भवति। जनः को जानीति जननि जपनीय जपविधौ। जपविधौ यदि यः विधिपूर्वकं न्यास ध्यान इत्यादि विधा गुरु परंपरातः अवाप्त मंत्रस्य महात्म्यं कः वक्तुं शक्नोति। ओके। तद्वक्त्रादथ नूतनार्थ विशदा वाणी मुदा निस्सरित। य नित्यशः यति त्रिपुरां विद्येशीं त्रिपुरां, एक त्रिपुरा विद्या एक विद्येशी त्रिपुरा अपि भवति। विद्येशी त्रिपुरा तत्र केवलं वाग्भव मात्रं भवति। यद्वा त्रिपुरा विद्या विद्यात्मिका अपि त्रिपुरा भवति। सौभाग्य विद्या इत्यादि त्रिपुरायाः बहवः पर्यायाः सन्ति। तद् गुरोः परम्परातः येन यादृशी विद्या प्राप्ता तत् सारस्वतार्थं भवति। विद्येशी त्रिपुरा विद्या त्रिपुरा तस्य फलं प्रोक्तं। तस्य एकस्यैव बीजस्य फलं भवति। अच्छा, त्रयाणां बीजानां सारस्वतं फलं भवति। वाग्भव बीजस्य फलं भवति दृष्ट्वा संभ्रम वस्तुकारी वस्तु दृष्ट्वा संभ्रमकारी वस्तु सहसा ऐ ऐ इति व्याहृतं येनाकूतवशादपीह वरदे बिन्दुं विनाप्यक्षते। तस्यापि ध्रुवमेव देवी तरसा जाते तवानुग्रहे वाचः सूक्ति सुधार सद्रवमुचो निर्यान्ति वक्त्राम्बुजा। तस्य केवल हेलयापि यदि बीजाक्षरस्य मुखादुच्चारणं भवति तस्य तादृशी तरंगायमानः हरिसूरिः लिखति सुरसरित कल्लोलवत्तरंगायमाना गीः गीरुल्लसति तस्य वाचि। प्रथमस्य द्वितीयस्यपि ककार लकार रहितस्य मदन बीजस्य अपि महत्सारस्वतम्। तत् सारस्वतमित्यवैति विरलः कश्चित् बुधश्चेत्। तार्तीय बीजस्य अपि तार्तीय बीजस्य एकस्तु मोक्षः फलं रोगादि उपशमः फलं। द्वितीयः अवान्तर फलं भवति ग्रंथादि कर्तृत्वम्। तकर्ता काव्यानां भवति महतां भंगि सुभगैः वचोभिर्वाग्देवी वदन कमला मोद मधुरैः। तो वाग्भव तार्तीय बीजस्य उपासकस्य ग्रंथादि रचना सामर्थ्यं जायते। उदितं योनीनाम् अंतराले मूर्धन इत्युपरीति क्षये जातम्। मूलाधारस्य मध्यात् ज्वलदनलनिभं वाग्भवं ज्योतिरुद्यत हृदपदमं प्राप्य दीव्यत् द्युमणिमनो अभ्यूरितम् अप्युद्गतं कामराजं तेषां ध्यानस्थान इहापि संप्रदायक्रमः अपेक्षते। लघुआचार्य मते तु ऐन्द्रस्यैव शरासनस्य ददति मध्ये ललाट प्रभां। तत्र ललाट मध्ये वाग्भवस्य हृदये कामबीजस्य मूर्धनि अस्य शक्तिबीजस्य ध्यानं क्रियते। अत्र मूलाधारात् और नाभिपर हृदय पर्यन्तं वाग्भवं हृदयम् आरभ्य भ्रूमध्य पर्यन्तं कामबीजं भ्रूमध्यम् आरभ्य सहस्रार पर्यन्तं शक्तिबीजम्। वस्य संग्रह श्लोकः अत्र वर्तते। मूलाधारस्य मूलाधारस्तमध्या ज्वलदननिभं वाग्भवं ज्योतिरुद्यत हृदपदवं प्राप्य दिव्यद्युमणि निभमतो अपि उद्गतं कामराज। प्राप्तं भ्रूमध्यपदमो धर्ममृतकरा कारमच्छामृताभिः। भ्रूमध्यात् और सहस्रार पर्यन्तम अच्छा अमृत अदभिः अच्छा अमृत स्वच्छ निर्मलम अमृत सदृशम प्राक्तम संपूर्यमाणं खलु तनुभुवनं चिन्तयेत भूति कामः। तो त्रयाणां बीजानां स्थानानि अत्र उल्लिखितम्। ओम तत्सत् परब्रह्मणे नमः।
अत्र संग्रहे लिखितं विद्येशीं त्रिपुरामिति प्रतिभजेद् यो वा जपे नित्यशः। प्रतिभजेत् ध्यानादिभिः विमर्शेण उक्त यथा प्रतिभजनं भवति, यथा प्रतिभजनं नाम ध्यानादिभिः ज्ञानेच्छा क्रिया इत्यादीनां ज्ञानशक्तिः ज्ञानशक्तिम् इच्छाशक्तिः क्रियाशक्ति इत्यनयोः साम्येन एवं यः भजति अस्य चिन्तनं करोति स तु सारस्वतं प्राप्नोति। संपत्त्या नृपनन्दिनी तत यशः पूरा भवेदिन्दिरा। न केवलं सारस्वतम और नृपनंदिनी इंदिरा, नृपनंदिनी इंदिरायाः सारस्वतम इंदिरा और राज्यादि सारस्वतम सारस्वतम प्राप्नोति न लक्ष्मीं प्राप्नोति संपत्त्या तद यशः पूरा भवेदिन्दिरा तस्यासौ प्रतियाति सर्वमुनिभिः संप्रार्थनीयं पदम। मुनीनां मुनिभिः संप्रार्थनीयं पदम मोक्षपदम कैवल्यपदवीं प्राप्नोति। सरस्वत्या लक्ष्म्या विधिहरसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा। चिरंजीवन्नेव क्षपित पशुपाशव्यतिकरः परानंदाभिख्यम रसति रसम त्वदभजनवा। तो एवं भगवता भाष्यकारेण अन्यत्रापि सौन्दर्यलहर्यादौ लिखितम्। अत्र मूले संक्षेपतो निगदित इति उपसंहार विद्येशीमिति तु तत् सफले तत् फलेन उपसंहारः कृत्स्नफलेन उपसंहारः प्रतिभजनम्। प्रतिभजन्निति भक्तिमान् नियमवान् वा अर्थः। तस्यैवं भूता इंदिरा भवेदिति च योजनीयम्। तत यशः पूरयेत् व्याप्त यशः समूह सर्वासु सर्वमुनिभिः संप्रार्थनीयं पदं त्रैपुरं पदम् चिदानंद पूर्ण स्वरूपम उक्तम। तो ये अस्य नवम फलस्य संक्षेपः वर्तते। त्रैपुरी विद्या सर्वासु विद्यासु अपि प्रशस्ता। अतएव त्रैपुरी विद्यायाः उपासकेन अवान्तरा सर्वापि अन्यासाम् अपि विद्यानां फलानि प्राप्यन्ते और त्रैपुर विद्यायाः परमं फलम् अर्थात अस्य किं परमं फलं कैवल्य फलम् अपि प्राप्यते। कैवल्यम् एव अत्र मुनिभिः अभिलषणीय पदम्। त्रैपुरं पदं तु त्रैपुरो विद्याम् उपास्य यदानीम् उपासते तदानीमेव प्राप्तम्। अस्य अवान्तरफलादि विषये कति संख्या जप्तेन कीदृशं फलं भवति और तत्सर्वम् अस्माभिः कस्मिन् योगिनी हृदये और वरिवस्या रहस्ये अस्माभिः अस्य बहु विस्तरः अधीतम्। तो शिवम मणि जी। जी स्वामीचरण। ये अस्य पीडीएफ अपलोड क्रियताम्। भेदव्यपदेशात् इति भेदव्यपदेशाच्च इति किं जातं भेदव्यपदेशाच्च भेदव्यपदेशाच्च परमेश्वरेण हिरण्यगर्भस्य अभेदात् जगत्कारणत्वम् अस्तु इत्याशङ्क्याः। इदानीं ये सूत्रं पूर्वपक्षपरः।
परमेश्वरस्य परमेश्वरेण हिरण्यगर्भस्य अभेदात् जगत्कारणत्वम् अस्तु इत्याशङ्क्या अस्तु ये पुरा एकवारम् उपरि आगतौ तद् तद् अभेदव्यपदेशात् च हिरण्यगर्भस्यपि जगत्कारणं किन्तु परमेश्वराभेदेनैव परमेश्वरेण परमेश्वरेण यावत् अभेदः तावदेव तत्र ये किम् आसीत् ये भवतां महारथमञ्जरीकारेण प्रतिभुवः अधमरण्यत्वादिवत् इति दृष्टान्तं दत्तं यथा कुलालस्य यत् कर्तृत्वं घटादिकर्तृत्वं किं परमेश्वरस्य घटादिकर्तृत्वं यद्वा कुलालस्यैव तो तत्र प्रोक्तं प्रतिभुवः अधमरण्यत्वादिवत् एव कुलालस्य घटादिकर्तृत्वं कुलालस्य घटादिकर्तृत्वे कर्तृत्ववत् हिरण्यगर्भस्यापि जगत्कर्तृत्वम् अभेदेनैव यतो हिरण्यगर्भः परमेश्वर व्यतिरिक्तं नास्ति किमपि तो अत्र आशंका भवति किं नाम तत्र आसीत् हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः इति भूतस्य जातः इति वचनात् एवमेव अत्र कदाचित् एवं भ्रमः मा भूत् यत् परमेश्वरस्य जगत्कारणत्वम् अभिप्रयन् श्रुतिरेवम् आह भूतस्य जातः पतिरेको आसीत् भूतस्य जातः इत्यत्र अस्य नैर्ऋतिको अर्थः तु भूतस्य जातः यस्मात् भूतानि जातानि कारणं तो तत् तादृशो अर्थः मा भूत् इति कृत्वा स्फुराणिखननन्यायेन पूर्वपक्षम् उपस्थाप्य तस्य पुनः तस्य पुनः सिद्धान्तं ग्राहयितुं स्थूणादिखननन्यायेन पुनः सूत्रं प्रवृत्तं भेदव्यपदेशात् च अस्यां महोपनिषदि परमेश्वर हिरण्यगर्भयो भेदो व्यपदिश्यते कारणत्वेन तत्र महोपनिषद पदेन श्वेताश्वतर उपनिषदेव मन्ये अत्र श्रीकण्ठाचार्येण स्वीकृतम् यदि यस्य परंपरा श्वेताचार्यम् आरभ्य कल्याणदेव पर्यन्तं वर्तते प्रथमा कति आसन् 24 उपोद्घाते एव वर्तते उपोद्घाते लिखितं 25 24 वा 20 वा तो गुरुक्रमः येषां शितिकण्ठम् आरभ्य श्वेताचार्यम् आरभ्य कल्याणदेव पर्यन्तं वर्तते तत्र शितिकण्ठाचार्यस्य एव श्वेतगुरुः एव श्वेताश्वतर तो श्वेताश्वतर उपनिषदि अस्य सम्बन्धात् तस्यैव नाम अत्र महोपनिषत् शिवतत्त्वस्य सर्वाधिकं प्रतिपादनं श्वेताश्वतर उपनिषदि वर्तते महोपनिषदि परमेश्वर हिरण्यगर्भयो भेदो व्यपदिश्यते तत्र हिरण्यगर्भ और परमेश्वरस्य भेदः वर्तते अभिमन्ता जीवो नियन्ता ईश्वर सर्वाभिमानी हिरण्यगर्भ इति तापनीय श्रुतिः अभिमन्ता जीवः कर्तृत्वादि अभिमानवान् नियन्ता ईश्वरः न नियम्यः नियामकः नियम्यः जीवः कदानीमपि नियामकः परमेश्वरः न भवति ईश्वरः सर्वाभिमानी हिरण्यगर्भः इति तापनीय श्रुतिः सर्वाभिमानी भवति नियंतृत्वाभिमानी और नियम्यत्वाभिमानी उभयत्र हिरण्यगर्भे हिरण्यगर्भः अपि आपादि एक जीव मुख्य एक जीववाद प्रक्रियायां तो हिरण्यगर्भः अपि जीव एव अन्ये सर्वे जीवाभासाः चिदाभासा वा इति तापनीय श्रुतेः समष्टिजीवे हिरण्यगर्भ इव परमेश्वरे व्यष्टिजीवात्मना गर्भे संचारो न घटत इति चेत् न हिरण्यगर्भस्यापि स्वाभिमानित्वं सर्वशरीराभिमानवत्वमेव तत् सर्वप्रपञ्चशरीरकस्य परमेश्वरस्य सर्वापि अवशिष्टम् इति तत्र व्यष्टिजीवात्मना गर्भसञ्चारादि युक्ति संकट इतरात् तो अत्र भेदव्यपदेशः कथं जातं व्यष्टिजीवात्मना और हिरण्यगर्भस्य और ईश्वरस्य अनयो एतेषां भेदः ब्रवीति महोपनिषत् इति चेत् न
तत् सर्वापि अविशिष्टम् इति तत्र व्यष्टिजीवात्मना गर्भसञ्चारादि युक्तिसङ्कट इतरेतरम् अतैव श्वेताश्वतरो उपनिषत् आम्नायते उपनिषदि आम्नायते एष हि देवः प्रदिशोऽनुसर्वा पूर्वो हि जातो सौ गर्भे अन्तः स एव जातः स जनिष्यमाणः प्रत्यञ्जनास्तिष्ठति सर्वतोमुखा सर्वेषां सर्वापि शङ्काः अत्र समाधीयन्ते स एव जातः स जनिष्यमाणः स एव जातः हिरण्य तत्र स्वयं स्वात्मानम् अकुरुत् स्वयं स्वात्मानमावीत एवं ज्ञानेच्छा क्रिया इत्यादीनां स्वयं स्वात्मानम् अकुरुत् अकरोत् स्वयं स्वात्मानम् अकरोत् तो तत्र तर्हि एव स्वयंभू इति इत्यपि स्वयंभू परभू स्वयंभू परिभू कविरमनीषी परिभू स्वयंभू अर्थान् विदधात् शाश्वतीभ्यः समाभ्यः इति ईशावास्य श्रुतिः अपि स्वयंभू इति पदं तत्र स्वयंभूपदेन ब्रह्माणं निर्दिशति प्रपञ्चसृष्टिहेतुकामनात्वं शिवसाधारणम् इति तावत् सम्प्रतिपन्नं तच्च हिरण्यगर्भस्य प्रजापतिरकामयत प्रजाः सृजेय इति बहुषु प्रदेशेषु श्रूयते तो परमेश्वरस्य एव तत्र एकस्यैव परमेश्वरस्य तत्तद्रूपेण तत्तत् सम्पादकं तत्तत् कृत्यस्य सम्पादकत्वं वर्तते तन्निरासयितुं प्रदर्शनार्थ उत्तरसूत्रम् अवतारयति प्रत्यञ्जनाः तिष्ठति सर्वतोमुखा इति किम् अन्तर्यामितया परमेश्वरः सर्वेषां प्रत्यगरूपः तिष्ठति इत्यर्थः अयं मन्त्रः किञ्चित् पाठभेदेन अत्रापि सूक्ते श्रूयते अन्यत्रापि अस्मिन् ये प्रत्यञ्जनः तिष्ठति सर्वतोमुखः इति महानारायणीये अपि वर्तते तस्माद् युक्तम् उक्तं नेतरो अनुपपत्तेः विगतसूत्रे प्रोक्तम् अन्यस्य तत्र नेतरोनुपपत्तेः अत्र अनुपपत्त्या नेतरो अनुपपत्तेः अनुपपत्त्या इतरः जीवः हिरण्यगर्भः वा जगत्कारणं नास्ति तत्र न हिरण्यगर्भ इति निर्दिष्टव्ये नेतर इति निर्देशो हिरण्यगर्भः परमेश्वरात् न विद्यते अतस्तत्र लक्षणासत्त्वं लक्षणसत्त्वं न दोषाय इति केषाञ्चित् मतं निरसितुं कृतः नैतरः इति निर्देशः तो नैतरः अर्थात् लक्षणासत्त्वात् तद्दोषः हिरण्यगर्भस्य भी परमेश्वर भिन्नत्वात् अच्छा पंचमूर्तिषु पंच ब्रह्म मंत्रेषु सद्यो जातः हिरण्यगर्भ एव मन्यते तन्निरास हेतु प्रदर्शनार्थ सत्वेन उत्तर सूत्रम अवतारयति परमेश्वरेण इति अत्र इदं शंका बीजम् प्रपंच सृष्टि हेतु कामनावत्वं शिव साधारणम् इति तावत् सम्प्रतिपन्नम् तच्च हिरण्यगर्भस्य प्रजापतिरकामयत प्रजासृजेयेय इति बहुषु प्रदेशेषु श्रूयते शिव प्रपंच सृष्टि हेतु कामनावत्वं शिव साधारणम् इति तावत् सम्यग् वर्तते शिवः शिशिक्षोन्मेषया शिवः स्व इच्छाशक्तिम् अवष्टभ्य इच्छाशक्तिं वशीकृत्य तत्र शिशिक्षावान् भवति सो कामयत लोकानुसृजा इति इत्यादिवत् किन्तु हिरण्यगर्भस्य प्रजापतिर्कामयत प्रजासृजेय इति बहुषु प्रदेशेषु श्रूयते अत्र प्रजापति हिरण्यगर्भ एव और न तु प्रजापतयः मरीचि तत्र पुलः क्रतु भृगु अंगिरादयः इति पूर्वमेव स्थापितम् अत्र एकवचन प्रयोगात् तत्र प्रजापति सप्तर्षि प्रभृतिषु प्रजापति इति पदे प्रजापति बहुवचन निर्देशात् अत्र प्रजापति इति पदेन हिरण्यगर्भ एव निर्दिष्टः
बहुय प्रदेशेषु श्रूयते यतस्तद्धेतुकात् अनुमानात् ब्रह्मा शिवो मे अस्तु सदाशिवो। ये ब्रह्मा शिवो में सदाशिवों को वर्तते। ईशान श्रुते अंतिमो भागः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा। यो ब्रह्मा ब्रह्मण उज्जभार प्राणेश्वर कृत्तिवास पिनाकी शिव हिरण्यगर्भवाचक समानाधिकरण्याच्च हिरण्यगर्भ शिवा भिन्नः। तत्र एकस्तु शिवा भिन्नः वर्तते, अर्थात शिव एव हिरण्यगर्भ। और अत्र शिवा ब्रह्मा शिवो में अस्तु सदाशिवम ब्रह्मा ब्रह्मणः उज्जभार प्राणेश्वरः ब्रह्मा एव अस्य शिवस्य एव ब्रह्मा ब्रह्मण उज्जभार प्राणेश्वर कृत्तिवासा पिना इति पर्यायाः सन्ति। शिव एव हिरण्यगर्भः इत्यपि शिवा भिन्नः हिरण्यगर्भः इति अत्र प्रतिपादितम्। अत एव पूर्वपुराणे वसुमनसो राज्ञो जन्म प्रभृति सूर्यभक्तस्य वसुमनसा नाम कश्चित् राजा आसीत्। जन्मना सूर्यभक्तः सावित्रीं जपति दीर्घं यावत् सूर्यस्य भगवतः आराधनेन तदवसाने तस्मै फलं दातुं सूर्यमण्डलाद् हिरण्यगर्भरूपेण प्रादुर्भूतस्य एव देवस्य क्षणान्तरे परमेश्वररूपेण दर्शनं मुक्तम्। अत्र हिरण्यगर्भ सूर्यमण्डलावच्छिन्न हिरण्यगर्भ तत्र लिखितम् अग्रे च वक्ष्यति। अत्र भानुर्मण्डलाद् रुद्र्यामपि वर्तते। सुमङ्गलः उतैनं गोपादशन् नरसिंहधार्य सदुष्टो मृडयातिः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीळुके अतो ये अस्य स्वानोहं तेभ्यो करं नमः। तत्र सूर्यस्य सूर्यमण्डलान्तरवर्तिनः शिवस्य एव हिरण्यगर्भरूपं रूपत्वं स्वीकृतम्। पूर्णे वर्षशते तस्य भगवान् उग्रदीदिति प्रादुरासीत् महायोगी भानुरमण्डल मध्यतः। सदृष्ट्वा देवभूषं मण्डलस्थं सनातनं स्वयंभुवम् अनाद्यन्तं प्रमाणं विस्मयं गतः। स नाम ये वसुमना नामधेय राजा तुष्टाव वैदिकेरमन्त्री सावित्र्या च विशेषतः क्षणाद् अपश्यत् पुरुषं तमेव परमेश्वरम्। सर्वादो हिरण्यगर्भे यत् पुरुषः औपनिषत् पुरुषः आसीत् आपरणखाग्रात् प्रतपति य एतस्मिन् मण्डले पुरुषः हिरण्मयः आदौ तस्य हिरण्यगर्भस्य दर्शनं कृत्वा स वसुमना राजा तस्य स्थाने तदनन्तरं शिवं दृष्टवान्। चतुर्मुखं जटामौलिम् अष्टहस्तं पंचमुखम् अत्र नास्ति, तो तमेव परमेश्वरं चतुर्भुजं चतुर्मुखं जटामौलि पृष्ठहस्तं अष्टहस्तं त्रिलोचनं चंद्र अवयव लक्ष्यमाणं। चंद्रावयव तत्र शिरसि चंद्ररेखा वर्तते। नरनारी तरुमहरो नरनारी तनुमहर नारीश्वरम् अर्धाम्बिकेशं मनीषं वपुराश्रयामि यत् लिखितं चंड्यां ध्याने तादृशं रूपं वसुमना राजा दृष्टवान्। भासयन्तं जगत्कृष्णं नीलकण्ठं स्वरश्मिभिः। ये दक्षिण भारतीय तत्र रुद्र प्रश्ने नमो हिरण्यबाहवे सेनान्ये दिशांच पतये नमः। तो हिरण्यबाहु इत्यस्य हिरण्यबाहु सूर्यान्तर्गत हिरण्यगर्भ हिरण्मय पुरुष एव तस्य अर्थः कृतम्। तस्मात् हिरण्यगर्भस्य शिवाभिन्नत्वात् तत्र लक्षणसत्त्वं दोषः नास्ति। अतस्तद्व्यावर्तनाय यत्नो न कार्य इति एतत् शङ्का निराकरणार्थं सूत्रं भेदव्यपदेशात् च। तो तत्र हिरण्यगर्भ सूर्यमण्डलान्तर्वर्ती हिरण्यगर्भे शिवबुद्धिः निधेय स एव हिरण्यगर्भः स एव शिवः और तस्यैव हिरण्यगर्भ स एव शिवः। एवं यदि योजना स्यात् हिरण्यगर्भ एव स शिव एव परमेश्वर एव हिरण्यगर्भरूपं विभरति और तेन रूपेण जगत्कारणत्वं तस्य भवति भेदव्यपदेशात् च।
इदानीं द्वितीयं सूत्रम् अस्मिन्नस्य च तद्योगं शास्ति इति सूत्राद् अस्मिन्निति पदस्य आनयनम् अभिप्रेत्य व्याचष्टे अस्याम् अस्मिन् अस्य च सूत्रे तु अस्मिन् भेदव्यपदेशात् च अस्मिन् अस्य च तद्योगं शास्ति। क्योंकि पूर्वपक्ष प्रथमेन सूत्रेण सिद्धान्तः अनेन सूत्रेण सिद्धान्तितम्। सूत्रे तु अस्मिन्निति पदम् उपनिषद् ग्रन्थाभिप्रायम् अस्मिन् महोपनिषदि। तो महोपनिषत् इत्यनेन श्वेताश्वतरः यद्वा महानारायणीयो उपनिषत् इत्यपि महोपनिषत् तत्र किं वर्तते भीमसेन तत्र किं वर्तते नामैकदेशग्रहणे नामग्रहणम् इति रीत्या महानारायणीयं महा उपनिषत् इत्यपि वक्तुं सृष्टम्। इव हिरण्यगर्भयो भेदे व्यपदिश्यमाने सन्नीते तद्वेदाभिप्रायेण यतः प्रसूते इत्यादि तः प्रसूते जगतां प्रसूति इत्यादिना जगत्प्रसूति कारणत्वादवर्णनम् इति नयनम् अत्यन्तम् अयुक्तम् इति भावः। यतः प्रसूता इत्यादिना जगत्प्रसूति कारणत्वादिवर्णनम् इति नयनम् अत्यन्तम् अयुक्तम् इति भावः। यो देवानाम् इति मन्त्रः शास्त्रयोनित्वाधिकरणे करणावसाने व्याख्यातः। यो देवानां प्रथमं बभूव विश्वादिपा रुद्रो महर्षि। यो देवानां प्रथमं बभूव रुद्रादिपो विश्वादिपो रुद्रो महर्षि। अस्मिन् मन्त्रे अस्य मन्त्रस्य शास्त्रयोनित्वाधिकरणे व्याख्यानं जातम्। अत्र शंका भवति ननु ब्रह्मणः सकाशात् रुद्रस्य उत्पत्तिः क्व शतध्वनिये ब्राह्मणे ब्रह्मणः सकाशात् रुद्रोत्पत्तिः इति लिखितम्। किञ्च उपरि क्रियते। अच्छा, रुद्रोत्पत्तिर्बहुषु प्रदेशेषु आम्नायते। तत्र ये केवलम् अत्रैव प्रायशः ब्राह्मणारण्यकग्रन्थेषु सर्वेषु एव ब्राह्मणारण्यकग्रन्थेषु किञ्चित् भेदपूर्वकम् एका एव वार्ता उपलभ्यते। तो तर्हि एव उक्तं बहुषु प्रदेशेषु आम्नायते। अविरोधार्थम् अयं मन्त्र इति व्याख्यातव्यः। हिरण्यगर्भयोः अभेद प्रतिपादकेषु मन्त्रेषु कश्चित् विरोधः नास्ति इति प्रतिपादनार्थं अस्य उपोद्बलकत्वेन यह सूत्रं प्रवृत्तं। कार्यत्वेन च यो रुद्राणां प्रथमं पुरस्ताद् विश्वाधिको रुद्रो महर्षि हिरण्यगर्भं पश्यत जायमाने महानारायणे। कार्यत्वेन यो देवानां प्रथमं पुरस्तात् यो देवानां प्रथमं पुरस्तात् विश्वाधिपो अत्र पाठवेद विश्वाधिपः वा विश्वाधिको वा। विश्वाधिकः यदि पाठेतु विश्वातीतः इति पाठः भवति। अत्यतिष्ठत् दशांगुलम्। तो दशांगुलम् अत्यतिष्ठत् इत्यस्य को अर्थः स भूमिं सर्वतः स्पृत्वा अर्थात व्याप्य और संपूर्णं प्रपंचम व्यापनोति और स्वयं च प्रपंचा अनवच्छिन्नतया उपरि तिष्ठति। अत्यतिष्ठत् दशांगुलम्। अत्र विश्वाधिकः विश्वातधिकः विश्वम् अतीत्य वर्तमानः इत्यर्थः भवति। पुरस्ताद् विश्वाधिकः भवति विश्वाधिपः। तत्र विश्वस्य नियामकत्वादि विपेक्षया विश्वाधिकः भवति। रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानम् इति ततो हिरण्यगर्भादेः सर्वप्रपञ्चस्य कारणत्वं कस्य ईश्वरस्यैव सिद्धम्। न तस्य जनितास्ति कश्चित् पुरा स्वयं तस्मात् जातः। यदि हिरण्यगर्भस्य कारणत्वम् अपि अभेदपेक्षया एव भवति, स्वातन्त्र्येण हिरण्यगर्भस्य कारणत्वं न भवति। अच्छा, महर्षि योग बलेन कालत्रय वृत्तांत साक्षात्कार समर्थो रुद्रः स्वाविर्भाव प्रागेव जातं स्वजनकं हिरण्यगर्भं जायमानस्य। अत्र आविर्भाव और उत्पत्ति इत्यनयोः भेदः वर्तते।
पूर्वमेव वर्तमानस्य आविर्भावः भवति। आविः नाम प्रकटीकरणम्। आविष्कारः यथा भवति देशभाषायां, पूर्वमेव वर्तमानस्य अज्ञानकारकम् आवरणं भङ्क्त्वा तेन ऐक्यं यदानीं भवति, तस्य प्रमा भवति, तस्य नाम भवति आवारकत्वम्। तस्य नाम भवति तस्य नाम भवति आविष्करणम्। आविष्कारः भवति यत् पूर्वमेव वर्तमानं तस्य प्रकटनम्। अत्रापि स्व आविर्भावात् प्रागेव जातं स्वजनकं हिरण्यगर्भं जायमानावस्थाविशिष्टं योगबलेन साक्षात् कृतवान् इति। रुद्रः पूर्वमेव वर्तमानः रुद्रः हिरण्यगर्भस्य ब्रह्मणः ललाटात् समुत्पन्नः। अन्यथा परस्पर विरोधेन अप्रामाण्यापत्तेः तत्र परस्पर विरोधः स्यात्। तो यह रुद्रः पूर्वमेव वर्तमानः तत्र आविर्भूतः स्वाविर्भावात् प्रागेव जातं स्वजनकं हिरण्यगर्भं जायमानावस्थाविशिष्टं योगबलेन साक्षात् कृतवान्। अन्यथा परस्पर विरोधेन अप्रामाण्यापत्तेः। श्रुतिवाक्येषु यदि पौर्वापरि विरोधः स्यात् चेत् तत्र किं भवति? अप्रामाण्य प्रसंगः स्यात्। अतएव श्रुतिवाक्यानां महता कौशलेन न्याय इत्यादि रीत्या वाक्यार्थः निर्णीयते। महर्षि योगबलेन रुद्रो महर्षिः योगबलेन कालत्रय वृत्तान्त साक्षात्कार समर्थः। तो स्वयं अहं पुरापि आसम्, पश्चात् रुद्रः अपि यत्र भवति अनादिबोधितः। अनादिबोधः रुद्रस्य बोधः अपि अनादिमत् वर्तते। रुद्रस्य कश्चित् ज्ञापयिता न भवति, यथा ब्रह्मणः ज्ञापयिता भवति। यो ब्रह्माणं विदधाति पूर्वं यो वै वेदाश्च प्रहृण्य तस्मै तद्वत् रुद्रस्य अनादिप्रबुद्धत्वं भवति, तस्य कश्चित् ज्ञापकत्वं रुद्रस्य न। अहमर्धविषये कोऽपि विद्वान् रुद्रः सर्वभूतान्तरात्मा शिवः अहं नास्मि इति न कोऽपि प्रत्येति। सर्वो जनाः अहम् अस्मीति सर्वेषां प्रत्ययः भवति। अतएव सर्वेषां अहम् अस्मि इति प्रत्ययानन्तरम् एव इतरा प्रतीतिर्भवति। तो कल्पभेदेन रुद्रस्य कश्चित् ब्रह्मणः क्वचित् नारायणादपि व्युत्पत्तिः श्रूयते। नारायणादपि रुद्रः ये तस्मिन् सप्तमे अध्याये वर्तते। आसो जनोन्मादकरी च माया ये किमा अस्मिन् लोभोत्तरोष्टो ये भगवतः नारायणस्य सकाशात् रुद्रः समुत्पन्नः इति भागवताः। विश्वादिको रुद्रः इति हिरण्यगर्भं जनयामास पूर्वम् इति तत्र रुद्रस्य ब्रह्मणः सकाशात् रुद्रस्य उत्पत्तिः। किन्तु श्वेताश्वतरपाठः अनध्ययनप्रयुक्तं। श्वेताश्वतरपाठानध्ययनप्रयुक्तं चेदं व्याख्यानं। तत्र हि द्वितीयाध्याये यो देवानां प्रभवश्चोद्भवश्च विश्वादिको रुद्रो महर्षिः एवं लिखितं। हिरण्यगर्भं जनयामास सनो बुद्ध्या शुभया संयुनक्तु। अत्र यत् साधारणतया प्रवृत्तं विवादः त्रिषु त्रिदेवेषु कः श्रेष्ठः कः कनिष्ठः इति प्रवादः वर्तते। तो वैष्णवेभ्यः विष्णुः श्रेष्ठः, शैवेभ्यः रुद्रः श्रेष्ठः और अन्येभ्यः वैदिकेभ्यः ब्रह्मा श्रेष्ठः इत्येव प्रतिपाद्यते। तो तेभ्यः तत् स्वस्व इष्टदेवतायाः प्राधान्येन इतरेषां व्याख्या क्रियते। किन्तु अत्र यतो हि रुद्रस्य अत्र प्रसङ्गः, अत एव रुद्रस्य एव तत्र प्राधान्यं। किन्तु रुद्रस्य सकाशात् ब्रह्मण उत्पत्ति न क्वापि श्रूयते। तत्र प्रमाणम् उपनिषत्तस्य उपोद्बलकत्वेन अस्य उपोद्बलकत्वेन दीयते रुद्रस्य उत्पत्तिः। देवानां प्रभवश्चोद्भवश्च विश्वादिको रुद्रो महर्षि हिरण्यगर्भं जनयामास पूर्वम्। विश्वादिको रुद्रो महर्षिः देवानां प्रभवश्च उद्भवश्च।
सनो बुद्ध्या शुभया संयुनक्तु इति अप्यस्य मंत्रस्य पाठो दृश्यते। अतस्तदनुसारेण तदीय चतुर्थाध्याय पाठे तैत्तिरीय पाठे च पश्यत इत्यस्य प्राग्वर्णित एव अर्थो ग्राह्यः। वस्तुतस्तु किंचित अदा क्रियते। वस्तुतस्तु नात्र वस्तुतस्तु नात्र कल्पभेदेन व्यवस्था। कल्पभेदेन व्यवस्था। तो तत्र ये कल्पभेदेन व्यवस्था भवति पौराणिकेषु। क्यों जी? तो ब्रह्मसूत्रस्य पुराणस्य तु केवलम् अस्य दृष्टान्तमात्रं दीयते, उदाहरणानि एव दीयन्ते। पुराणेभ्यः केवलं वैदिकम् अत्र प्रासंगिकं भवति। तो कल्पभेदः भवति पौराणिकानां स्मार्तानां वा व्यवस्था। तो अत्र कल्पभेदेन अर्थात् कस्मिंश्चित् कल्पे ब्रह्मणः सकाशात् रुद्रस्य उत्पत्ति, कस्मिंश्चित् सकाशे रौद्रकल्पे कदाचित् शिवस्य रुद्रस्य सकाशात् ब्रह्मणः उत्पत्ति, कदाचित् नारायणात् ब्रह्मा जायते, क्वचित् नारायण रुद्रः जायते, क्वचित् रुद्रात् नारायण ब्रह्मा जायते। एवं तस्य ध्यानान्तस्तस्य ललाटात् स्वेदो पतत ता इमा आपः प्रतता आसु तासु दीचो हिरण्यमयं ब्रह्मण्डं तत्र ब्रह्मा चतुर्मुखो जायत। नारायणस्य ललाटात् ध्यायतः नारायणस्य ध्यानान्तस्थितस्य ललाटात् स्वेदो पतत तस्य स्वेदकणिकया हिरण्यगर्भः जातः। अथ पुनरेव नारायणः सो अन्यत कामो मनसा ध्यायत तस्य ध्यानान्तस्थस्य ललाटात् त्र्यक्षः शूलपाणिपुरुषो जायत। बिभ्रत सत्यं ब्रह्मचर्यं तपो वैराग्यम् इति श्रुत्यन्तरयोस्तु ब्रह्मसा पाठात् एतौ द्वौ बुभुधश्रेष्ठौ प्रसादक्रोधजौ मम मया दर्शितपन्थानौ संसारकारकौ इति महाभारते उभयोः एव नारायणस्य ललाटादुत्पत्तिः इति प्रतिपादितम्। ततो मे सहसोत्पन्नः प्रसादो मुनिपुङ्गव। तदनन्तरं सहसा प्रसादात् चतुर्मुखः जातः और क्रोधात् रुद्रः जातः। तदन्तरे अभवत् क्रोधः कस्माच्चित् कारणात् तव आत्मनो मुनिषूर्दला तत्र देवो महेश्वरः। रुद्रः क्रोधात्मको यज्ञे शूलपाणिः एवं एकवारम् अस्य पारायणं जातं, तथापि स्थूला तत्र पुनः अस्य पुनः एकवारम् आम्रेडनं स्यात्। रुद्रः क्रोधात्मको यज्ञे उपरि क्रियतां बालक। रुद्रः क्रोधात्मको यज्ञे शूलपाणित्रिलोचन तेजसा सूर्यसंकाश त्रैलोक्यं संहरन्निव इति पूर्वपुराणे नारायणवचनैः ब्रह्मणाच्च रुद्रशब्देन स एव मूर्त्यन्तर्गतो संहाररुद्रो ग्रहीत। अत्र संहाररुद्रः प्रतिपादितः, न तु रुद्रः यदि कालाग्निरुद्रः भवति, तदनन्तरं भवति कूष्माण्डाः, शतरुद्रः, शतरुद्रीयः। रुद्राणाम् अपि बह्व्यः कोटयः सन्ति, तेषु एकः त्रिमूर्त्यन्तर्गतसंहाररुद्रः। यथा ब्रह्मणा सृष्टिः और विष्णोः स्थितिः, एवं यस्य रुद्रस्य संहारः। जो प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः। यह त्रिगुणातीतः यः शिवः प्रबलतमसे तत्संहारे हराय नमो नमः। तत्संहारे यो हरः प्रवृत्तः तस्य अत्र उल्लेखः स एव संहार रुद्र इति पदेन निर्दिष्टः। कथं ब्रह्म प्रभवस्य हि रुद्रस्य स्थाणुरित्यसाधारणं नाम। अस्य असाधारणं नाम रुद्र ब्रह्म प्रभवस्य हि रुद्रस्य स्थाणुः इति नाम कथम्? यथोपेन्द्रस्य विष्णुः इति यदूदवहस्य कृष्ण ब्रह्म प्रभवस्य ब्रह्मनियोगात् सृष्टो प्रवृत्तं जरामरणहीनानां सृजन्तं एवं भूता प्रजामासाक्षेदिति पुनर्ब्रह्मवचनात् सृष्टेन निर्वृत्तं रुद्रं प्रस्तुत्य स्वात्मजैरैव तैरुद्रैर्निवृत्तात्मया व्यतिष्ठत।
तो इदानीं भगवान् रुद्रः तत्र सृष्टिं रौद्रीं सृष्टिं सृजन् आसीत् तदानीं ब्रह्मणा निवारितः भो एवं विधां सृष्टिं माकर्षीः इति ब्रह्मणा निवारितः सन् रुद्रः तत्र स्थाणुवत् लोष्ठवत् स्थितः अतैव ब्रह्मणः नाम स्थाणु इति अभूत्। नो चेत् स्थाणु यदि कस्मैचित् लोष्ठस्थाणु इति नामभिः कस्मैचित् उल्लिखित चेत् स तु वराकः कुपितः स्यात्। स्थाणुः तो तत्र यथा यदुद्वः कृष्णस्य नाम उपेन्द्रः विष्णोर्नाम तद्वदेव हीनान् एव सुजन्तम् एवं भूता प्रजा मा साक्षी इति पुनर्ब्रह्मवचनात् सृष्टेर्निवृत्तं रुद्रं प्रस्तुत्य स्वात्मजैरेव ते रुद्रैर्निवृत्तात्मया व्यतिष्ठत। तो इदानीं रुद्रः निवारितः सः अवष्टब्धः सृष्टिकर्मात् उपरतः स लोष्ठवत् स्थाणुवत् स्थाणुवृक्षस्य ये खूंठ इति देशभाषायां तद्वत् स्थितः तेन तस्य देवदेवस्य शूलिनः नाम स्थाणुरभूत्। ततः देवोऽसौ न प्रसूते शिवाः प्रजाः। तत्र शिवा प्रजा शैवी सृष्टिः ततः परं शिवः न निर्मात्। ऊर्ध्वरेता स्थिताः स्थाणुर्यावदाभूत संप्लवम् इति शिवपुराणे। तदनन्तरं यावत् आभूत संप्लवं पंचमहाभूतानां यावत् प्रलयः न भवति तावत् शिव ऊर्ध्वरेता स्थितः ततः प्रकृति विश्वात्मा न प्रसूते शिवा प्रजा स्थाणुवत् निश्चलो यस्मात् सितस्थाणुरथ स्मृत इत्यादि पुराणे च स्थाणुः एव स्थाणुशब्दात् शिवस्य सृष्टिकर्मात् उपरतस्य शिवस्य अवस्थितिरेव स्थाणु इति पदेन प्रोक्तम्। किञ्चित् उपरि क्रियताम्। अद्य उपास्यते तिग्मतेजा व्रतो भूतैः सहस्रशः इति मैनाके शिवस्य सन्निधानम् उक्त्वा नरनारायणो ब्रह्मा यमः स्थाणुश्च पंचमः। स्थाणु इति यमस्य पर्यायः। नरनारायणौ ब्रह्मा यमः स्थाणुः अर्थात रुद्रः शिवः मैनाके शिवस्य सन्निधानम् उक्त्वा तत्र इहापि स्थाणुः नाम संहाररुद्र एव। यतो हि संहाररुद्रः पुरा सृष्टिं कुर्वाणः ब्रह्मणा निवारितः। तो संहार एव तस्य मुख्यं कृत्यम् आसीत्। अतएव स्थाणुः पंचमः। उपासते यत्र परं सहस्रयुगपर्यय इति तदपासकेषु परगणनं कृतं राजधर्मे च भूयस्य भगवान् ध्यात्वा चिरं शूलवरायुधः तस्य निकायस्य चकार एकैकमीश्वरं देवानामीश्वरं चक्रे देवं दशशतेक्षणम् इन्द्रः यमं वैवस्वतं चापि पितॄणाम् अकरोत्पत्तिं रुद्राणामपि चेशानं गोप्तारं विदधे प्रभु महात्मानं महादेवं विशालाक्षं सनातनम् इति तस्य शिवनियम्येषु परगणनं कृतम्। अच्छा, इतः परम् अस्य कौर्मवचनम् और अस्य अग्रे ये कस्मिन् वर्तते किञ्चित् उपरि क्रियताम्। ये अस्माभिः द्वितीयवारं पठितम्। स्थाणुनाम्नो रुद्रस्य नामान्तरं राजधर्मानुशासने महाभारतेऽपि बहुरूपो विशालाक्ष शिवस्थाणुरुमापति इति तस्य प्रयोगात्। स्थाणु इति शिवस्य पर्यायत्वेन प्रयुक्तम्। अनन्तरं स देवः सर्वभूतात्मा महादेवः सनातनः असंख्यातसहस्राणां रुद्राणां स्थानम् अव्ययम्। असंख्यातसहस्ररुद्रापि भवन्ति। असंख्याताः सहस्राणि ये रुद्रादिभूम्याम् एकागुं सहस्रयोजनेव धनुवानि तनमसि ये असंख्यातसहस्रा रुद्राणाम् अपि एकं स्थानं भवति। युगानाम् आयुषोर्हासं विज्ञाय भगवान् शिवः संचिक्षेप ततः शास्त्रं महार्थं ब्रह्मणा कृतं वैशालाक्षमिति प्रोक्तं तदिन्द्रं प्रतिपद्यते इति तत्प्रणीते नीतिशास्त्रे वैशालाक्षसमाख्या कीर्तनात्। तत्र विशालाक्षी इति नाम वैशालाक्ष, विशालाक्षी इति नाम वैशालाक्षस्य
वैशालाक्षस्य पत्नीत्वेन विशालाक्षी इति नाम काश्यां विशालाक्षी इति रूपेण भगवती स्थिता तस्माद् उपपन्न इति अयं मुक्तो व्यवस्था। तो एतावता शिवस्य स्थाणुत्वं कथं युक्तिसङ्गतम् और शिवस्य तत्र सहस्रा आभूत संप्लवम युगानां ह्रास आयुषो ह्रासं विज्ञाय भगवान तत्शास्त्रम असंख्यात सहस्र रुद्राणाम अव्ययम स्थानम भगवतः देवस्य महादेवस्य सनातनः स्थानं वर्तते। युगानां आयुषो ह्रासं विज्ञाय भगवान शिवः ततः शास्त्रम महार्थम महार्थशास्त्रम यद् ब्रह्मणा विनिर्मितं महार्थशास्त्रम तत्र निक्षिपितं विशालाक्षमिति प्रोक्तं तदिन्द्रः प्रतिपद्यते तत्प्रणीते नीतिशास्त्रे वैशालाक्ष समाख्य कीर्तनात् च तत्र विशालाक्ष वैशालाक्ष तत्र वैशालाक्ष नाम कश्चित् नीतिशास्त्रं वर्तते तस्मिन् सम्पूर्णं ये संक्षिप्य यतो हि युग आयुषः ह्रासं भवति जनाः सम्मुखास्नेन अधिगन्तुं न शक्ष्यन्ति इति कृत्वा भगवता वैशालाक्ष नाम नीतिशास्त्रं प्रणीतं तस्माद् उपपन्ना इयं मुक्त व्यवस्था किं भगवतः स्थाणु इति नाम कथम् उत्पन्नम् और भगवतः बहुरूपो विशालाक्ष शिवस्थाणुरुमापति तत्र रूपत्वं किं विशालाक्षत्वं किं और शिवस्थाणुत्वं किं ये बहुरूपगर्भ इति कश्चित् स्तोत्रं वर्तते। बहुरूपगर्भ इति यदा अस्माभिः स्वच्छन्दतन्त्रे अधीतं तत्र बहुरूप नाम बहुरूपाष्टकं बहुरूपगर्भम् इति स्वच्छन्दभैरवस्यैव पर्यायः। एवमेव बहुरूपः विशालाक्षः शिवः स्थाणुः उमापतिः इति तत्तत् एषाम् एकैकस्य नाम्नः पृथक् पृथक् कश्चित् रहस्यं वर्तते। अतएव स्थाणु इति यत्पुरा ये प्रसङ्गात् आपतितम् अत्र प्रसक्तानुप्रसक्तिः इति प्रसृतानुप्रसृतिः जाता किन्तु प्रसङ्गः आसीत् कस्य स्थाणुः इत्यस्य शिवस्य पर्यायत्वं कथम्। ओम नमो अखिलार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पलिके तिलके दिलाविने सदानंद तनस्वात् परमात्मा